वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला कृते सर्वेभ्यः सर्वाभ्यश्च स्वागतं सुस्वागतं व्याहरामि। एतत् प्रथमं पत्रं भवति। विषयः लघुशब्देन्दुशेखरग्रन्थस्य संज्ञाप्रकरणम्। आदौ लघुशब्देन्दुशेखरग्रन्थस्य मङ्गलाचरणविषये चर्चा क्रियते। अस्य पाठस्य मुख्यांशाः एवं भवन्ति। लघुशब्देन्दुशेखरे मङ्गलाचरणं, श्लोकानाम् अन्वयप्रकारः, पदानाम् अर्थविश्लेषणं, लघुशब्देन्दुशेखरम् इति पदं फणिसस्यापि विशेषणं, मनोरममार्धदेहम् इति पदस्य अर्थनिर्णयः एवं मनोरममार्धदेहम् इति पदं फणिसस्यापि विशेषणं सतीदेवी पदस्य साधुत्वप्रतिपादनम्। लघुशब्देन्दुशेखरग्रन्थस्य रचयिता नागेशभट्टः। अयं नागेशः बहून् ग्रन्थान् रचितवान्। विभिन्नेषु शास्त्रेषु ग्रन्थप्रणयनं नागेशेन कृतम्। अयं नागेशः न केवलं व्याकरणविषये अपि तु सर्वेषु विषयेषु ग्रन्थान् रचितवान्। व्याकरणशास्त्रे लघुशब्देन्दुशेखरः, बृहत्शब्देन्दुशेखरः, लघुमञ्जूषा, बृहन्मञ्जूषा, परमलघुमञ्जूषा, परिभाषेन्दुशेखरः, स्फोटसिद्धिः एवं आदयः ग्रन्थाः नागेशेन विरचिताः। एवं च व्याकरणशास्त्रस्य अन्तिमः परिष्कर्ता नागेशः आसीत्। 17 ख्रीष्टाब्दे अयं नागेशः जन्मग्रहणं कृतवान्। 1650 इति तस्य कालः इति ऐतिहासिकैः निर्णीतः। अयं नागेशः महाराष्ट्रीयः ऋग्वेदीयः ब्राह्मणः आसीत्, परन्तु तस्य अध्ययनं काश्याम् एव सञ्जातम्। अयं कुब्जः आसीत्। 16 वर्षपर्यन्तं काश्याम् इतस्ततः भ्रमणं कृतवान्। शास्त्रं नाधीतवान्। एवं च मल्लयोद्धा आसीत्। एकदा काश्याम् एका पण्डितसभा समायोजिता। तत्र नागेशः गतवान्। अत्र किं भवति, किं प्रचलति इति जिज्ञासया। तत्र गत्वा अग्र आसने उपविष्टः। कियत्कालानन्तरं यदा महान्तः पण्डिताः समागताः, ते अर्धचन्द्रं दत्वा
नागेशं निष्कासितवान्। तदानीं सः प्रतिज्ञां कृतवान्, एकदा शस्त्रम् अधीत्य अत्र समागत्य शास्त्रार्थं करिष्यामि इति प्रतिज्ञां कृतवान्। ततः हरिदीक्षितात् व्याकरणशास्त्रं नागेशेन समधितम्। एवं च महान् पंडितः संजातः। तस्य न कोऽपि पुत्रः आसीत्, न कापि कन्या। अतएव सः स्वयं लिखति, लघुशब्देन्दुशेखरः मम पुत्रः, मंजुषा च मम कन्यका। किन्तु वाराणस्यां श्रुतिः वर्तते, तस्य एका कन्या आसीत्। यद्वा भवतु, अस्य लघुशब्देन्दुशेखरग्रन्थस्य रचयिता अयं सर्वतन्त्रस्वतन्त्रः नागेशभट्टः। तस्य परिचयः मंगलाचरणे एव वर्तते। भवन्तः जानन्ति, ग्रन्थादौ, ग्रन्थमध्ये, ग्रन्थान्ते च मंगलं समाचरेत् इत्यादि स्मृतिविधिवाक्यं वर्तते। मंगलाचरणं भवति शिष्टपरम्परा। यज्जताचरति श्रेष्ठः तत्तत् देवोत्तरजनः इति न्यायेन स्वकीयग्रन्थनिर्माणसमये मंगलं समाचरितं ग्रन्थकारैः विघ्नविनाशाय, ग्रन्थसमाप्त्यर्थं, ग्रन्थप्रचाराय प्रसाराय च मंगलम् आचरणीयम्। सस्सु अपि बहुषु मंगलेषु कादम्बर्याः समाप्तिः नैव स्यात्। विनापि मंगलं ग्रन्थसमाप्तिः दृश्यते। वस्तुतः विघ्नध्वंसः एव मंगलस्य फलम्। समाप्तिस्तु प्रतिभाने नैर्मल्यादि नानाकारण सापेक्षा भवति। विघ्नबाहुल्यात् वा तत्र ग्रन्थस्य परिसमाप्तिः नैव जाता। मंगलस्य ग्रन्थपरिसमाप्तौ कारणत्वे संदिग्धेपि शिष्टपरम्परा निर्वाहाय सर्वैः ग्रन्थकारैः आदौ मंगलाचरणं विहितम्। वैयाकरणैरपि यं परम्परा स्वीकृता अष्टाध्याय्यां पाणिनिना वृद्धिरादैचीति सूत्रे विधेयस्य वृद्धिशब्दस्य पूर्वपाठः मंगलवाचकः। सिद्धे शब्दार्थ संबंधे इति वार्तिके मंगलार्थं सिद्ध शब्दम आदितः प्रयुक्ते कात्यायनः। भाष्येपि अथ शब्दानुशासनम् इत्यत्र अथ शब्दः मंगलार्थक। महाभाष्ये आदौ प्रथमं वाक्यं भवति, प्रतिज्ञावाक्यं भवति, अथ शब्दानुशासनम्। अत्र आदौ अर्थशब्दः प्रयुक्तः। अयम् अथ शब्दः मंगलार्थक। मंगलादीनि शास्त्राणि प्रथन्ते इति ब्रुवन् मंगलस्य शास्त्रप्रथायाम् अपि हेतुत्वं स्वीकृतं पतञ्जलिना। मंगलवाचकानां शब्दानां विघ्न ग्रंथ समाप्ति प्रति कारणता भर्तृहरिः अभिमता। बाधाध्वंसने अभ्युदय संपादने च शब्दानां सामर्थ्यम अंगीकृतं भर्तृहरिणा। यथा शब्दाः तथैव दृश्यन्ते विषयापहरणादिषु इति भर्तृहरिणा उक्तम्। मंगलम त्रिविधं भवति। एकम् आशीर्वादात्मकं, द्वितीयं नमस्कारात्मकं, तृतीयं
वस्तु निर्देशात्मकं च। प्रथमम् आशीर्वादात्मकम्, आशीषः अभीष्टप्रार्थनम्, बाधः उच्यते अनेन इति बाधः, बाधः नाम वाक्यम्, अर्थात अभीष्टार्थ प्रार्थनबोधक वाक्य रूपं भवति आशीर्वादात्मकम्। द्वितीयं नमस्कारात्मकम्, नमस्कारः स्वापेक्षया उत्कर्षबोधनानुकूलः करशिरः संयोग विशेषादि रूपः, कराभ्यां पादस्पर्शादि रूपो वा व्यापारः, तद्बोधवाक्यात्मकं नमस्कारात्मकम्। तृतीयं भवति वस्तुनिर्देशात्मकम्, नमस्कार्य देवतादि गुणगणवर्णनात्मकं, यथा अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रियायगतो यतः। वाक्यपदीये इदं मंगलाचरणं भर्तृहरिणा प्रदर्शितं। शिष्टपरम्पराम् अनुसृत्य नागेशेनापि लघुशब्देन्दुशेखरग्रन्थे मंगलाचरणं निबद्धम्। लघुशब्देन्दुशेखरग्रन्थस्य आदौ मंगलाचरणं निबध्नाति नागेशः। पातञ्जले महाभाष्ये कृतभूरि परिश्रमः शिवभट्टसुतो धीमान् सतीदेव्यास्तु गर्भजः। याचकानां कल्पतरोः अरिकक्षहुतासनात् शृङ्गवेरपुराधीशात् रामतो लब्धजीविकः। नत्वा फणिशं नागेशः तनुते अर्थप्रकाशकं मनोरममार्धदेहं लघुशब्देन्दुशेखरम्। अत्र त्रयः श्लोकाः उपनिबद्धाः नागेशेन। तेषां त्रयाणां श्लोकानाम् अन्वयप्रकारः अधुना प्रदर्श्यते। अन्वयः एवं भवति। पातञ्जले महाभाष्ये कृतभूरि परिश्रमः शिवभट्टसुतः धीमान् सतीदेव्यास्तु गर्भजः। याचकानां कल्पतरोः अरिकक्षहुतासनात् शृङ्गवेरपुराधीशात् रामतो लब्धजीविकः नागेशः। फणिशं नत्वा मनोरममार्धदेहं लघुशब्देन्दुशेखरं तनुते। अत्र श्लोके क्रियापदं भवति तनुते। एवं च एतत् कर्तृवाच्ये वर्तते। यतेव कः तनुते इति प्रश्ने नागेशः तनुते उत्तरम् आयाति। नागेशः तनुते। किं तनुते इति प्रश्ने कर्मवाचकं पदं भवति लघुशब्देन्दुशेखरं। नागेशः लघुशब्देन्दुशेखरं तनुते। किं कृत्वा? फणिशं नत्वा। नागेशः फणिशं नत्वा लघुशब्देन्दुशेखरं तनुते इति वाक्यस्य अर्थः। तदनन्तरं जानि प्रथमन्तपदानि सन्ति तानि सर्वाणि पदानि नागेशस्य विशेषणानि सन्ति। कः नागेशः? कृतभूरि परिश्रमः नागेशः। कुत्र कृतभूरि परिश्रमः? पातञ्जले महाभाष्ये। कः नागेशः? शिवभट्टसुतः नागेशः।
कः नागेशः धीमान् नागेशः, कः नागेशः गर्भजः, कस्याः सतीदेव्याः गर्भजः, कीदृशः नागेशः लब्धजीविकः नागेशः, कस्मात् लब्धजीविकः रामतः लब्धजीविकः, अतएव प्रथमान्तं यत् पदं तत् नागेशस्य विशेषणम्। एवं च यत् द्वितीयान्तं पदं तत्तु लघुशब्देन्दुशेखर ग्रन्थस्य विशेषणम्। किं भूतं लघुशब्देन्दुशेखरं मनोरममार्धदेहम्, किं भूतं अर्थप्रकाशकं मन लघुशब्देन्दुशेखरम्। एवं च जानि पंचम्यन्तपदानि सन्ति तानि सर्वाणि रामतः इत्यस्य विशेषणानि। कस्मात् रामतः, शृङ्गवेरपुराधीशात् अरिकक्ष्य हुतासनात् याचकानां कल्पतरोः इति सर्वाणि पदानि रामतः विशेषणानि सन्ति। अत्र जानि प्रथमन्तानि पदानि सन्ति तानि सर्वाणि नागेशस्य विशेषणानि, जानि पंचम्यन्तानि पदानि दृश्यन्ते तानि सर्वाणि रामस्य विशेषणानि, द्वितीयान्तपदद्वयं लघुशब्देन्दुशेखरस्य विशेषणम्। एवम् अत्र अन्वयः विधेयः। आदौ वर्तते पातञ्जले महाभाष्ये कृतभूरि परिश्रमः, अस्य अर्थः प्रदर्श्यते। पतञ्जलिना निर्मितं पातञ्जलं, तस्मिन् पातञ्जले इति। सर्वेषु शास्त्रेषु आचार्यैः व्याख्यानं कृतं तत्सर्वं भाष्यम् इति कथ्यते। यथा शारीरकभाष्यं, श्रीभाष्यं, शाङ्करभाष्यं, न्यायभाष्यं, प्रशस्तपादभाष्यं, सांख्यप्रवचनभाष्यं, सावरभाष्यम् इत्यादीनि सर्वाणि व्याख्यानानि भाष्यपदेन अभिधीयते। परन्तु पाणिनीय व्याकरण सूत्राणां यत् व्याख्यानं पतञ्जलिना विहितं तत्तु महाभाष्यम् इति नाम्ना प्रसिद्धम्। किं तावतत्र महत्त्वम्? अत्र स्वइष्ट्या स्वग्रन्थपूरकत्वं महत्त्वम् इति। अत्र महाभाष्ये प्रश्नोत्तरक्रमेण व्याख्यानं भवति। यत्र यत्र दूषणम् अस्ति तत्र तत्र प्रत्याख्यानं पतञ्जलिना कृतं, यत्र न्यूनता दृश्यते तत्र इष्टिवचनं पाणिनिना प्रणीतम्। अतएव एतद्भवति महाभाष्यम्। एवं च महाभाष्येति कथनेन भाष्यन्तराणां व्यावृत्तिः सिद्धा भवति। तर्हि पुनरपि पातञ्जले इति पदोपादानं किमर्थम् इति जिज्ञासा उदेति। अर्थात् महाभाष्यम् इत्युक्ते पतञ्जलिना प्रणीतं यत् भाष्यं तदेव महाभाष्यम् इति सर्वे जानन्ति। अतः तत्र पातञ्जले इति विशेषणस्य आवश्यकता नास्ति इति शङ्का। वस्तुतः अत्र आदौ पातञ्जलपदस्मरणं मङ्गलार्थं भवति। यद्यद् विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा इति गीतावचनं वर्तते। अनेन ज्ञायते यत्
विभूतिमतः शेषावताररूपस्य वैशिष्ट्यसम्पन्नस्य पतञ्जलेः नामश्रवणम् अपि ग्रन्थकर्तुः अध्येतॄणां च मङ्गलाय भवति। केषाञ्चित् मते पातञ्जलमहाभाष्यम् इति विशिष्टं नाम भवति। नाम्नः एकदेशग्रहणेन व्यवहारो दृश्यते। यथा देवदत्तः दत्तः इति, महाभाष्ये भाष्ये इति, बहुषु स्थानेषु भाष्ये स्पष्टं भाष्ये ध्वनितम् इति प्रयोगः दृश्यते। अथवा पातञ्जले नाम योगशास्त्रे महाभाष्ये च कृतभूरि परिश्रमः इत्यर्थः करणीयः। चकारं विनापि कदाचित् समुच्चयस्य प्रतीतिर्भवति। योगशास्त्रं पतञ्जलिना प्रणीतं तदुक्तं योगेन चित्तस्य पदेन वाचां मलं शरीरस्य तु वैद्यकेन इति। अनेन योगशास्त्रस्य रचयिता पतञ्जलिः इति गम्यते। कृतभूरि परिश्रमः इत्यत्र बहुव्रीहिसमासः। कृतः भूरि परिश्रमः येन स कृतभूरि परिश्रमः नागेशः। भूरि शब्दस्य अर्थः भवति अधिक, अर्थात् कृतः अधिकः परिश्रमः येन सः कृतभूरि परिश्रमः। सः कः? नागेशः। अर्थात् योगशास्त्रे महाभाष्ये च नागेशेन अधिकः परिश्रमः कृतः इति तेनैव प्रोक्तम्। वस्तुतः नागेशः तेभ्यः गुरुपादेभ्यः हरिदीक्षितेभ्यः 18 वृत्तिभिः महाभाष्यम् अधीतवान्। तत्र नागेशस्य विशेषणवाचकानि पदानि सन्ति। धीमान्, शिवभट्टसुतः, सतीदेव्यास्तु गर्भजा। एतेषां पदानाम् अर्थः प्रस्तूयते। वारंवार परिश्रमेण अध्ययनेन च तस्य नागेशस्य सूक्ष्मातिसूक्ष्मतत्त्वचिन्तनशक्तिः नास्ति इति प्रश्नः समुदेति। अर्थात् प्रत्युत्पन्नमतिसम्पन्नः सूक्ष्मबुद्धिविशिष्टो नागेशः न इति प्रतीयते। अतः अस्य सन्देहस्य निराकरणाय नागेशः ब्रवीति यत् सः धीमान्, धी नाम बुद्धिः, बुद्धिः अस्य अस्ति इति धीमान्। अत्र अस्त्यर्थे मतु प्रत्ययः। धीमान् शब्दस्य अर्थः भवति बुद्धिमान्। शिवसदृशः नागेशस्य पिता, पार्वती सदृशी तस्य माता। एतेन तस्य सत्कुल प्रसूनत्वं ध्वन्यते। याचकानां कल्पतरोः अरिकक्ष्यहुतासनात् शृङ्गवेरपुराधीशात् रामतः इति वाक्यस्य अर्थनिर्णयः क्रियते। अन्नदाता, भयत्राता इत्यादि वचनेन पंचविधाः पितरः स्मृताः। तेषु पंचविधेषु पितृषु अन्नदातुः स्मरणं कृतं नागेशेन। रामसिंहः नागेशभट्टस्य अन्नदाता आसीत्। तस्य अन्नदातुः व्यक्तित्वं प्रतिपादयति नागेशः। याचकानां कल्पतरुः इति। याचकानां कृते
अयम रामसिंहः कल्पतरुः सदृशः। कल्पतरुः नाम देवानां वृक्षविशेषः। यत् अस्माभिः काम्यते तत् सर्वम् अयं कल्पतरुः वृक्षविशेषः प्रददाति। तथैव रामसिंहः सर्वं ददाति। एतेन राज्ञः उदारता दानवीरता च प्रतीयते। रामतः इति पदस्य अन्यत् विशेषणं भवति अरिकक्ष्य हुतासनात् इति। अरयः नाम शत्रवः एव कक्ष्याः। कक्षा शब्दस्य अर्थः भवति शुष्कतृणानि अथवा शुष्कवनम्। अरिकक्ष्याः तत्र हुतासनः नाम बह्निः। अग्निसंयोगे शुष्कतृणानां शुष्कवनस्य वा यादृशी स्थितिः भवति तथैव रामसिंहस्य समीपे शत्रूणां तादृशी स्थितिः आसीत् इति नागेशेन उक्तं। याचकानां कृते अयं रामसिंहः कल्पतरुः भवति अरिकक्ष्य हुतासनात् इत्यपि विशेषणं तेन प्रदत्तम्। अनेन अनुमीयते रामसिंहः तत्र सम्यक् राजा आसीत्। एतेन राज्ञः अपराजेयता ध्वन्यते तथा च मृत्युभङ्गस्य संभावना नास्ति इति सूचिता। अर्थात यदि राज्ञः राज्यं गतं तर्हि कदाचित् वृत्तिः नैव लभ्यते इति एतादृशी शंका नास्ति इति नागेशेन प्रतिपादितम्। शृङ्गवेरपुराधीशात् इति अन्यत् विशेषणं वर्तते। शृङ्गवेरपुरस्य अधीशः नाम स्वामी शृङ्गवेरपुराधीशः। तस्मात् शृङ्गवेरपुराधीशात्। अल्लाहाबाद समीपे शृङ्गवेरपुर नामकस्य नगरस्य राजा आसीत् रामसिंहः। तस्मात् प्रतिमासम् 8 मुद्राः प्राप्यन्ते स्म इति नागेशः कथयति। लब्धजीविकः नागेशः। अस्य अर्थस्तु एवं भवति। लब्धजीविकः इत्यत्र बहुव्रीहिसमासः। लब्धा जीविका येन स लब्धजीविकः अर्थात् प्राप्तवृत्तिकः नागेशः। कः नागेशः? लघुशब्देन्दुशेखर ग्रंथ रचयिता नागेशः। सर्वतंत्र स्वतंत्रः सकल संस्कृत वाङ्मय कोविदः अयं नागेशः पाणिनीय व्याकरणस्य अन्तिमः परिष्कर्ता अस्ति। महाराष्ट्रियाणां ऋग्वेदशाखाध्यायिनां देशस्य ब्राह्मणानां शिवभट्टानां पुत्रः आसीत् नागेशः। अत्र श्लोके कर्तृवाचकं पदं भवति नागेशः। मंगलाचरणे नागेशः स्वनामग्रहणं कृतवान्। अत्र मनसि शंका याति मंगलाचरणे स्वनामग्रहणं कथं कृतं नागेशेन इति। यतोहि तत्र वचनम् अस्ति आत्मनाम गुरोर्नाम नामातिकृपणस्य च श्रेयस्कामो न गृह्णात्
ज्येष्ठापत्य कलत्रयोः इति स्मृतिवचनं वर्तते। अत्र स्वनाम उच्चारणं निषिद्धमस्ति। गुरुः नाम नोच्चारणीयं, स्वनाम नोच्चारणीयं, कृपणस्य अपि नाम न उच्चारणीयम्। अत्र कथं नागेशः स्वनाम गृह्णाति इति शंका उदेति। अत्र समाधानम् एवं भवति, स्वनाम्नः उच्चारणे निषेधो अस्ति, परन्तु लेखने दोषो नास्ति। स्मृतौ नोच्चारयेत् इति अर्थे गृह्णीयात् इति पदं प्रयुक्तं। ग्रहधातोः उच्चारणार्थकतया उच्चारणस्य परश्रवणगोचरस्य वैखरीनादस्य एव निषेधविषयत्वात् लेखने दोषः नास्ति। अथवा नागानाम् ईशः नागेशः इति व्युत्पत्त्या नागेश शब्दस्य अर्थः भवति पतञ्जलिरेव। स एव नागेशस्य हृदये स्थित्वा इमं ग्रन्थं लिखति। अत्र नागेशपदं न स्वनामबोधकं किन्तु पतञ्जलिवाचकम् इत्यपि समाधानं वर्तते। नत्वा फणिशम् इत्यस्य अर्थः निरूप्यते। नमस्कारात्मकं मङ्गलम् आचरितं नागेशेन। नत्वा नमस्कृत्य इत्यर्थः। स्वनिष्ठ अपकृष्टत्व प्रकारक बोधनानुकूल व्यापारो नमस्कारः। स्वपदेन नमस्कर्ता गृह्यते। स्वनिष्ठो यः अपकृष्टत्व प्रकारको बोधः तादृश बोधनानुकूलः ज्ञानजनकः व्यापारः करचरण संयोगादि रूपः येन नमस्कार्य अपेक्षया आत्मनः अपकर्षः अवगम्यते। स एव व्यापारः नमस्कार पदार्थः। फणीसं नाम फणीनाम् ईशं, सर्पाणाम् अधीशं फणीशं। पतञ्जलेः शेषनागत्वात् फणीश शब्दस्य अर्थः भवति पतञ्जलिः, अर्थात् पतञ्जलिं नमस्कृत्य इति अर्थः निष्पन्नः। मनोरममार्धदेहम् इति पदं लघुशब्देन्दुशेखरस्य विशेषणम्। मनोरममार्धदेहम् इति पदस्य तिस्रः व्युत्पत्तयः सन्ति। आदौ मनोरमा नाम सिद्धान्तकौमुदी ग्रन्थस्य टीका। सा एव उमा मनोरमा। उभयोः रमणीयत्वेन साम्यम् अस्ति। मनोरमोमा अर्धदेहः यस्य लघुशब्देन्दुशेखर ग्रन्थस्य सः मनोरममार्धदेहः। तं मनोरममार्धदेहम् इति। एतेन प्रौढमनोरमायाम् उक्तार्थानां विषयाणां विस्तरेण अत्र विचारो विहितः इति सूच्यते। तत्र द्वितीया व्युत्पत्तिः भवति मनोरममायाः अर्धं द्यति नाम खण्डयति इति मनोरमो मार्धदा। अत्र दो अवखण्डने इति धातुः वर्तते। तत्र आत्वे कृते दा इति भवति। आतोनुपसर्गे कः इति सूत्रेण
क प्रत्यय धातु घटक आकारस्य लोपे स्त्रियां टप् प्रत्यये एतन् रूपं निष्पन्नम्। तादृशी इह नाम चेष्टा यस्य ग्रन्थस्य मनोरममार्धदेयः तं मनोरममार्धदेहम्। एतेन प्रौढ़मनोरमया अगतार्थता सूचिता। प्रश्नः आगच्छति, यदि सिद्धान्तकौमुदी ग्रन्थस्य व्याख्या भट्टोजीदीक्षितेन कृता, प्रौढ़मनोरमा नाम्नी व्याख्या तेन विहिता, तर्हि लघुशब्देन्दुशेखर ग्रन्थस्य का आवश्यकता इति प्रश्ने नागेशः एकमेव पदं प्रददाति, मनोरममार्धदेहम् इति। अनेन सूच्यते प्रौढ़मनोरमायां यः विषयः आलोचितः तस्य विस्तरेण मया विचारः करिष्यते। एवंच मनोरमायां यः त्रुटिपूर्णः सिद्धान्तः वर्तते तस्य खण्डनमपि मया करिष्यते। एतेन स्वग्रन्थस्य लघुशब्देन्दुशेखरस्य वैशिष्ट्यमस्ति, आवश्यकतापि अस्ति इति तेन सूच्यते। लघुशब्देन्दुशेखरम् इत्यस्य अर्थः एवं भवति। लघुशब्देन्दुशेखरः इति ग्रन्थविशेषः। लघवः शब्दाः एव इन्दुः नाम चन्द्रः इति लघुशब्देन्दुः। शब्दः इन्दुः इति अनयोः अर्थप्रकाशकत्वेन साधर्म्यम् अस्ति। अतः शब्दे चन्द्रत्वारोपः। सः लघुशब्देन्दुः शेखरः प्रधानं यस्मिन् स लघुशब्देन्दुशेखरः तं लघुशब्देन्दुशेखरम् इति। अत्र लघुशब्देन्दुशेखरम् इति यत् पदम् अस्ति तत् पदं फणिसस्यापि विशेषणं भवितुम् अर्हति। अत्र श्लोके फणिसम् इति द्वितीयान्तं पदं वर्तते, लघुशब्देन्दुशेखरम् इत्यपि द्वितीयान्तं पदम्। अतः लघुशब्देन्दुशेखरम् इति फणिसम् इति पदस्य विशेषणं भवितुम् अर्हति। अतः अत्र पक्षे लघुशब्देन्दुपदस्य अन्या व्युत्पत्तिः अपि वर्तते। तद्यथा शब्दः इव इन्दुः शब्देन्दुः अर्थात् एककलात्मकः चन्द्रः। सः शेखरे मस्तके यस्य सः लघुशब्देन्दुशेखरः। अथवा लघुशब्देन्दुः शिखरः नाम अलङ्काररूपः वा यस्य तं लघुशब्देन्दुशेखरं फणिसं शिवं नत्वा इति अर्थः। अत्र फणिसशब्देन शिवः गृह्यते। यदि लघुशब्देन्दुशेखरम् इति पदं फणिसस्य विशेषणं भवति तर्हि मनोरममार्धदेहम् इति पदम् अपि फणिसस्यापि विशेषणं स्यात्। यदि लघुशब्देन्दुशेखरपदस्य अर्थो भवति शिवः, फणिसशब्दस्यापि अर्थः भवति शिवः, तर्हि मनोरममार्धदेहस्यापि अर्थः शिवः इति प्रतिपादनीयः, अन्यथा असङ्गतिः स्यात्। अतः अस्य पदस्य व्युत्पत्तिः इत्थं करणीया। मनोरमा नाम रमणीया या उमा, उमा नाम पार्वती,
सा एव अर्धदेहः अर्धशरीरः यस्य सः मनोरममार्थदेहः। नाम शिवः तं फणीशं शिवं नत्वा इत्यर्थः। यतोहि भगवतः शिवस्य अर्धनारीश्वरत्वात् अर्धशरीरभूता पार्वती इति पुराणात् अवगम्यते। अत्र ग्रन्थपक्षे एको अर्थः, शिवपक्षे द्वितीयो अर्थः तंत्रेण स्वीकार्य। सती देव्यास्तु गर्भजः इति श्लोके वर्तते। तर्हि सतीदेवी पदस्य कथं साधुत्वम् इति जिज्ञासा भवति। सतीदेवी इत्यत्र सतीपदस्य देवीपदेन साकं कर्मधारय समासे पुंबत कर्मधारय जातीय देशीयेषु इति सूत्रेण पुंबत भावः प्राप्नोति। अतः सतीदेव्याः इति प्रयोगः कथं कृतः नागेशेन। एवं च अत्र पुंबत भावः कथं न विहितः तेन इति शंका समायाति। वस्तुतः अत्र साधु कार्यकारित्व विशिष्ट तद व्यक्तित्वस्य प्रवृत्ति निमित्तं स्वीकृतम्। अतः अत्र अभासित पुंस्कत्वाभावात् पुंबत भावो न प्राप्नोति। अथवा सतीं पार्वतीं दिव्यतिः पातिव्रत्येन जेतुम् इच्छति इति व्युत्पत्तिः स्वीकरणीया। अत्र कर्मण्यन् इति सूत्रेण अण् प्रत्यये उपपदमतिं सूत्रेण उपपद समासे च सतीदेवी पदस्य साधुत्वं भवति। अत्र ज्ञापः संज्ञा छन्दसो बहुलम् इत्यनेन सतीपदे ह्रस्वः स्यातिति शंका न करणीया। यथा कालिदासः इत्यत्र ह्रस्वः भवति तथैव अत्र सतीदेवी इत्यत्र कथं न ह्रस्वः इति प्रश्नः आगच्छति। किन्तु ज्ञापः संज्ञा छन्दसः बहुलम् इत्यत्र बहुलग्रहणात् ह्रस्वः नैव कृतः, अथवा संज्ञात्वभंगभयात् ह्रस्वः न कृतः। एवं प्रकारेण मंगलाचरण श्लोकस्य व्याख्या विहिता। अधुना निष्कर्षः प्रस्तूयते। मंगलाचरणं भवति शिष्टपरंपरा। विघ्न विनाशाय ग्रंथ समाप्त्यर्थम ग्रंथ प्रचाराय प्रसाराय च मंगलम आचरणीयम्। मंगलम त्रिविधं भवति। आशीर्वादात्मकं, नमस्कारात्मकं, वस्तु निर्देशात्मकं। लघु शब्देन्दुशेखरे मंगलाचरणत्वेन त्रयः श्लोकाः उपनिबद्धाः। कृतः भूरि परिश्रमः येन इति विग्रहे बहुव्रीहि समासः। नागेशस्य पिता शिवभट्टः, माता सतीदेवी, अन्नदाता रामसिंहः। लब्धजीविकः इत्यत्र बहुव्रीहि समासः। लब्धा जीविका येन सः। फणीश शब्दस्य अर्थद्वयमस्ति। पतंजलिः शिवश्च। फणानामीश फणिशः शेषनागत्वात् पतंजलिः। लघवः शब्दाः एव इन्दुः लघु शब्देन्दुः। सः शेखरः प्रधानं यस्मिन् इति लघु शब्देन्दुशेखरः। ग्रंथपक्षे अयम् अर्थः। शब्दः एव इन्दुः
शब्देन्दुः लघुश्चासौ शब्देन्दुः लघुशब्देन्दुः सः शेखरे मस्तके यस्य च लघुशब्देन्दुशेखर। अयम् अर्थः शिवपक्षे संघटते। स्वनाम उच्चारणे दोषः लेखने न दोषः। नागानामिषः इति व्युत्पत्त्या नागेश पदं पतञ्जलिवाचकम् इत्यपि भवितुमर्हति। मनोरममार्धदेहम् इति लघुशब्देन्दुशेखरस्य विशेषणं। फणीसः इत्यस्यापि विशेषणम्।